श्रीमते राघवेन्द्राय सर्वाभीष्टप्रदायिने मन्त्रालय निवासाय गुरुराजाय मङ्गलम्। श्रीमते राघवेन्द्राय सर्वाभीष्टप्रदायिने मन्त्रालय निवासाय गुरुराजाय मङ्गलम्। सीतापते विधिकरार्चितकूर्मराजा भण्डारतो नृहरितीर्थमुनीन्द्रलब्धा आनन्दतीर्थमुनिवंशयतीन्द्रपूज्या श्रीमूलराम भवतात्तव सुप्रभातम्। सीतापते विधिकरार्चितकूर्मराजा भण्डारतो नृहरितीर्थमुनीन्द्रलब्धा आनन्दतीर्थमुनिवंशयतीन्द्रपूज्या श्रीमूलराम भवतात्तव सुप्रभातम्। श्रीरामदूत हनुमन्यदुनाथदूता श्रीभीमसेन वररौप्य पुरावतारा श्रीव्यासहृत्प्रियतमामितशुद्धबुद्धे श्रीमध्वराज भवतात्तव सुप्रभातम्। श्रीरामदूत हनुमन्यदुनाथदूता श्रीभीमसेन वररौप्य पुरावतारा श्रीव्यासहृत्प्रियतमामितशुद्धबुद्धे श्रीमध्वराज भवतात्तव सुप्रभातम्। ब्रह्माज्ञयादितिकुले बहुदोषपूर्णे जातोऽपि भक्तिभरितो भुवनं समस्तम् योऽपि पवोति विशदां वरशङ्कुकर्णा श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। दैत्येश्वरं हरिविरोधि हिरण्यकं योनीनयो हरिपदं पितरं स्वभक्त्या प्रह्लादमर्च्य हरिसम्भवकारणात्मन् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। सोमान्वयोद्भव समस्तसुराजमौले भूभारसंहरणतोषित कृष्णमूर्ते बाह्लीकराज बहुराज सुधर्मधामन् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। श्रीकृष्णदेव नृपतिः सकलं स्वराज्यम् यस्मै स्वमप्यमलयार्पयदात्मभक्त्या श्रीव्यासराजविदुषां वरदिव्यमूर्ते श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। श्रीमूलरामपदपङ्कजलोलभृङ्गा श्रीपूर्णबोधमतरम्यसुधाब्धिचन्द्रा श्रीगौतमान्वयविभासकभव्यसूर्या श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। स्वीयान् समस्तनिगमान् प्रविलोक्य सूक्ष्मैः सद्भाष्यसङ्ग्रहमिषे यदुवर्यवक्त्रे श्रीजैमिनिर्यमभिपूजयतेति मोदात् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। स्पष्टार्थकैरनतिविस्तृतसूक्ष्मवाक्यैः सूत्रार्थभासकमवेक्ष्य च तन्त्रदीपम् व्यासो यशोभिरभिपूरयते सदायम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। स्वस्वीयशास्त्रगतमर्थमतोऽधिकम् च दृष्ट्वा यतीन्द्रकृतिषु प्रणयाति नम्राः अर्चन्ति पाणिनिमुखायमगाधबोधाः श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। रम्या सुधा परिमलोल्लसिता च कास्ते सच्चन्द्रिकापि सुशुभे विलसत्प्रकाशा टीकास्थलेषु रमितैः स्फुटभावदीपैः श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। रम्यार्थरत्नपरिभूषितसर्वगात्रा सर्वाश्रुतिस्वशिरसा सहितेन्दिरायम् आरोप्य रक्षति सदा निगमान्तराज्ये श्रीराघवेन्द्र भवतात्तव सुप्रभातम्।
श्रीवेङ्कटार्यवरतिम्मणगोपिकाम्बा दम्पत्यनुत्तमतपःफलवैणिकाग्र्या दारिद्र्यदुःखभयभञ्जनपुण्यमूर्ते श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीवेङ्कटार्यवरतिम्मणगोपिकाम्बा दम्पत्यनुत्तमतपःफलवैणिकाग्र्या दारिद्र्यदुःखभयभञ्जनपुण्यमूर्ते श्रीराघवेन्द्र भवता तव सुप्रभातम्। आनन्दतीर्थ जयतीर्थ कवीन्द्रतीर्थाः श्रीरामचन्द्र विबुधेन्द्र जयेन्द्र तीर्थाः आशिष्यतं प्रददति स्पृहयन्ति यस्मै श्रीराघवेन्द्र भवता तव सुप्रभातम्। वादीन्द्रतीर्थ सुमतीन्द्र मुखास्तुवन्ति कर्मं दिनो गुरुगुणस्तवनैरुदारैः त्वां पश्यताननुगृहाण दयार्द्रदृष्ट्या श्रीराघवेन्द्र भवता तव सुप्रभातम्। गार्हस्थ्यमुत्तममयाचितलब्धवृत्त्या कष्टेन यो निरवयो ह्यधुनाश्रितान् स्वान् सर्वेष्टलाभपरिपुष्टतनून् करोषि श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीमत्सुधीन्द्रवरयोगि सरस्वतीभ्यां सम्प्रेरितो यतिरभूर्बहुनाश्रमेण मन्त्रान् जपस्यनुदिनं जगतीन् पुनासि श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीमत्सुधीन्द्रवरयोगि सरस्वतीभ्यां सम्प्रेरितो यतिरभूर्बहुनाश्रमेण मन्त्रान् जपस्यनुदिनं जगतीन् पुनासि श्रीराघवेन्द्र भवता तव सुप्रभातम्। गङ्गादिपुण्यसरितः प्रणयादिबद्धाः सद्रत्नहेमजलकुम्भशतैरिदानीं त्वां स्नापयन्ति विधिवत्यजयोगनिद्राम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। गङ्गादिपुण्यसरितः प्रणयादिबद्धाः सद्रत्नहेमजलकुम्भशतैरिदानीं त्वां स्नापयन्ति विधिवत्यजयोगनिद्राम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। मन्दारपुष्पदधिकुङ्कुममुख्यवस्तु प्रत्यर्प्य मङ्गलकरं वनितामुनीनां नीराजनं विदधतेऽद्य सुरत्नदीपैः श्रीराघवेन्द्र भवता तव सुप्रभातम्। एते च कश्यपमुखामुनयः श्रुतिस्थैः आशीर्वचोभिरधुनाशिषमर्पयन्ति लब्ध्वाशिषं वरमथार्थिजनाय दद्याः श्रीराघवेन्द्र भवता तव सुप्रभातम्। एते नृपाधनचयं बहुवाहनस्थम् आनीय दर्शनकृते बहिरावसन्ति तान् पावयाद्य कृपया निरपेक्षयोगिन् श्रीराघवेन्द्र भवता तव सुप्रभातम्। एषा समस्तजनता पररात्रकाले शीतार्दितापि दधती वसनं जलार्द्रम् त्वां सेवतेध परिपूरय तत्तदिष्टम् श्रीराघवेन्द्र भवता तव सुप्रभातम्। श्रीमूलरामजय दिग्विजयाख्यरामान् वैकुण्ठवासमथ पूजयितुं समेहि सर्वेऽप्यमी विधिकरा विहितात्मकृत्याः श्रीराघवेन्द्र भवता तव सुप्रभातम्। धन्या इमे तव गुणस्तवनैरसङ्ख्यैः कण्ठोद्गतैर्दश दिशामशुभं हरन्ति शृण्वन्ति देवसुजनानतकन्धरेण
श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। छात्रा इमे परिमलादिनिबन्धपाठ्यभागावलोकनकृतः पठनाय सज्जाः। उत्तिष्ठ पाठय सुधामधुरारवेण श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। शास्त्रेषु पूर्णधिषणा अपि पण्डितास्ते द्वार्यासते स्वबहुसंशययापनाय। उत्तिष्ठ छिन्दि हृदयस्थितसंशयांस्तान् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। मन्त्रालये सुरुचिरे वरतुङ्गभद्रा तीरं गते सकलदैवतसन्निधाने वृन्दावने निवसते गुरवेऽर्पितोऽहम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। मन्त्रालये सुरुचिरे वरतुङ्गभद्रा तीरं गते सकलदैवतसन्निधाने वृन्दावने निवसते गुरवेऽर्पितोऽहम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। सन्तानसम्पदति शुद्धविरक्तिभक्तिविज्ञानमुक्तिमुख सर्वफलप्रदातः वाग्देहसौष्ठवकराति पवित्रमूर्ते श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। चिन्तामणिः सुरतरुः सुरधेनुपूर्वा भक्तेष्टदानकुशले त्वयि नम्राः स्वीये पदे समभिषिच्य समर्चयन्ति श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। नानर्तिभक्तिभरपूरितदासगोष्ठिम् विस्मृत्य देहमुतलोकमिमं स्मरन्ति त्वां स्मारयन्त्यतुलनारदगानगोष्ठिम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। खञ्जोऽपि धावति जडः कवितां विधत्ते मूकोऽपि वक्ति बहु पश्यति सर्वमन्थः एडः शृणोति कृपया तव पश्य लीलाम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। खञ्जोऽपि धावति जडः कवितां विधत्ते मूकोऽपि वक्ति बहु पश्यति सर्वमन्थः एडः शृणोति कृपया तव पश्य लीलाम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। वृन्दावनेषु जगतीतलमध्यगेषु सर्वेषु सन्निहितया बहुरम्यमूर्त्या सर्वेष्टमाकलय संत्यज भूमिशय्याम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। श्रीकृष्णभक्तिमतुलामवलम्ब्यमाने सर्वास्ति शक्तिरिति डिण्डिमघोषपूर्वम् यो बुधस्वमहिमातिशयप्रकाशैः श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। तं त्वत्समं विदधतो भवतः प्रभावम् दृष्ट्वा जहाति जनता खलु नास्तिकत्वम् आस्तिक्यवर्धन जगद्गुरुवर्य भूमन् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। तं त्वत्समं विदधतो भवतः प्रभावम् दृष्ट्वा जहाति जनता खलु नास्तिकत्वम् आस्तिक्यवर्धन जगद्गुरुवर्य भूमन् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। ऐरावत प्रमुखदैवतवाहनानि सिद्धानि सर्वविबुधैरभियापितानि तेषु स्थितो महिगतो दिश भक्तकामान् श्रीराघवेन्द्र भवतात्तव सुप्रभातम्। येत्येति भक्तिभरिताः सुजयेन्द्रतीर्थाः वृन्दावनोद्भव समात्रिशते महेऽस्मिन् अञ्चन्ति हेमकवचेन गुरो समेहि श्रीराघवेन्द्र भवतात्तव सुप्रभातम्।
श्रीराघवेन्द्र भवतात्तव सुप्रभातम् त्वत्सुप्रभातपठनस्य सुखम् प्रभातम् भूयात्त्वदीयकृपया मम सुप्रभातम् त्वत्सुप्रभातकवनस्य च सुप्रभातम् श्रीराघवेन्द्र भवतात्तव सुप्रभातम् त्वत्सुप्रभातपठनस्य सुखम् प्रभातम् भूयात्त्वदीयकृपया मम सुप्रभातम् त्वत्सुप्रभातकवनस्य च सुप्रभातम् येनोद्धृतः पापकूपाल्लक्ष्मीनारायणाभिदः अञ्चाम्यहमुपाध्यायः सुप्रभातेन तम् गुरुम् येनोद्धृतः पापकूपाल्लक्ष्मीनारायणाभिदः अञ्चाम्यहमुपाध्यायः सुप्रभातेन तम् गुरुम्।